भारतस्य त्रिदिवसीय यात्रार्थम् आगता डेन्मार्क देशस्य प्रधानमन्त्री पदारूढा मेट्टी फ्रेडरिक्सनः अद्य प्रधानमन्त्रिणा नरेन्द्रमोदिना सह द्विपक्षीयं सम्भाषणं करिष्यति। अत्र अवसरे उभयोः देशयोः पारस्परिकसम्बन्धानां सर्वेषु अपि पक्षेषु चर्चा, हरितकार्यनीतिक सहभागितायाः प्रगतेः च समीक्षा भविष्यति इति सम्भाव्यते। 68 वर्षानन्तरं टाटा सन्स् समूहेन पुनः एयर इंडिया समवायः सघोष विक्रयपूर्वकम् अधिगृहीतः। टाटा सन्स् समूहेन एयर इंडिया समवायार्थं 18,000 कोटि रूप्यकाणां घोषः कृतः। एयर इंडिया समवायस्य स्वामित्वानन्तरं टाटा समूहः 15,300 कोटि रूप्यकात्मकस्य ऋणस्य भारं सहिष्यति। भारतस्य कोविड-19 सूच्यौषधस्य विदेशेषु अपि प्रभावः। हंगरी, सर्बिया देशाभ्यां भारतस्य कोविड-19 सूच्यौषध प्रमाणपत्रेभ्यः दत्ता मान्यता। एषा मान्यता शिक्षा, व्यवसाय, पर्यटनेषु गतिशीलतायाः सुविधाः प्रदास्यति। 136 देशानां समूहैः समवायानाम् उपरि न्यूनतम व्यावसायिक करम् अधिगृहीत्य सहमतिः। 2023 न्यूनातिन्यूनं 15% व्यावसायिक करं मानं स्थापयितुम् ऐतिहासिक्यां विश्वसन्धौ हस्ताक्षरम्। पञ्चवारं IPL विजेतृदलं मुम्बै इण्डियन्स् प्ले आफ् प्रक्रियातः बहिर्भूतम्। एतेन हैदराबादं 42 धावनाङ्कैः पराजितम्। अपरतः रॉयल चैलेंजर्स बेंगलुरु दलेन दिल्ली कैपिटल्स दलं 7 क्रीडकैः पराजितम्। श्वः दिल्ली चेन्नई दलयोः मध्ये प्रथमं क्वालिफायर द्वन्द्वं भविष्यति। अभिवादये, अहम् अस्मि दिव्यानंद झा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। भारतस्य त्रिदिवसीय यात्रार्थम् आगता डेन्मार्क देशस्य प्रधानमन्त्री पदारूढा मेट्टी फ्रेडरिक्सनः अद्य प्रधानमन्त्रिणा नरेन्द्रमोदिना सह द्विपक्षीयं सम्भाषणं करिष्यति। एषा अद्य सायं राष्ट्रपतिना रामनाथ कोविन्देन सह अपि संवादं करिष्यति। डेन्मार्क प्रधानमन्त्रिणः भारतयात्रावसरे उभयोः देशयोः पारस्परिकसम्बन्धानां सर्वेषु अपि पक्षेषु चर्चा, हरितकार्यनीतिक सहभागितायाः प्रगतेः च समीक्षा भविष्यति इति सम्भाव्यते। उभौ देशौ पारस्परिकहितस्य क्षेत्रीयान् बहुपाक्षिकान् च विषयान् अभिलक्ष्य अपि चर्चां करिष्यतः। गते वर्षे सेप्टेम्बर मासे अन्तर्जालीये शिखर सम्मेलने भारत डेन्मार्काभ्यां हरितकार्यनीतिक सहभागितायै स्वीकृतिः दत्ता आसीत्। फ्रेडरिक्सनः समाजस्य प्रबुद्ध सदस्यैः, छात्रैः च सह अपि संवादं करिष्यति। ध्यानास्पदम् अस्ति यत् भारत डेन्मार्कयोः मध्ये व्यापारनिवेशयोः सम्बन्धः सुतरां दृढः अस्ति। डेन्मार्कस्य 200 समवायाः भारते कार्यरताः सन्ति। अपरतः भारतस्य 60 समवायाः डेन्मार्के कार्यं सम्पादयन्ति। फ्रेडरिक्सनस्य यात्रया उभयोः देशयोः मैत्रीपूर्णसम्बन्धाः भूयः अपि दृढाः भविष्यन्ति इति सम्भाव्यते। टाटा सन्स् समूहेन एयर इंडिया समवायः सघोष विक्रय प्रक्रियया अधिगृहीतः। टाटा सन्स् समूहः एयर इंडिया समवायार्थं 18,000 कोटि रूप्यकाणि घोषितवान्। प्रशासनानुसारं दिसंबर मासं 2021 वर्षं यावत् एयर इंडिया समवायस्य विनिवेशस्य प्रक्रिया पूरयिष्यति। प्रशासनेन 2009 वर्षतः अधुना यावत् 1.1 लाख कोटितः अधिकः एयर इंडिया समवाये निवेशः कृतः। मार्च मासं 2021 वर्षं यावत् एयर इंडिया समवायस्य उपरि 44,239 कोटि रूप्यकाणां ऋणम् आसीत्, यद्धि 2021 वर्षे अगस्त मासं यावत् विवर्ध्य 61,562 कोटिः अभवत्। एतस्मात् 44,679 कोटि रूप्यकाणां ऋणं स्पेशल पर्पस वेहिकल एयर इंडिया एसेट्स होल्डिंग इत्यस्मै प्रकल्पाय अर्पयिष्यते। अर्थात् एयर इंडिया समवायस्य उपरि स्वामित्वानन्तरं टाटा समूहः 15,300 कोटि रूप्यकाणां ऋणं सहिष्यते। भारतीय रिजर्व बैंकस्य अध्यक्षः शक्तिकांत दासः गतदिने द्वैमासिक्याः मौद्रिकनीतेः घोषणाम् अकरोत्।
श्रीमता दासेन उक्तं यत् कुसीदमितिः किमपि परिवर्तनं विना 4% स्थास्यति। अपरतः प्रतीपकुसीदमितिः अपि 3.35% भविष्यति। Based on an assessment of the evolving macroeconomic and financial conditions and the outlook, the MPC voted unanimously to maintain status quo with regard to the policy repo rate and by a majority of 5-1 to retain the accommodative policy stance. Consequently, the policy repo rate remains unchanged at 4% and the stance remains accommodative as long as necessary to revive and sustain growth on a durable basis and continue to mitigate the impact of COVID-19 on the economy while ensuring that inflation remains within the target going forward. The marginal standing facility, that is MSF rate, and the bank rate remain unchanged at 4.25%. The reverse repo rate also remains unchanged at 3.35%. श्री दासः अवदत् यत् भारतीय रिजर्व बैंकस्य अनुसारि प्रवर्तमानस्य वित्तवर्षस्य कृते सकलदेशीयोत्पादस्य वृद्धेः अनुमानं यथावत् 9.5% एव अस्ति। The projection for real GDP growth is retained at 9.5% for the current year, that is 21-22, and this consists of 7.9% in Q2, 6.8% in Q3 and 6.1% in Q4 of 21-22. Real GDP growth for Q1 of next financial year, that is 22-23, is projected at 17.2%. जम्मू कश्मीरे श्रीनगरे आरक्षिदलम् अभिलक्ष्य आतंकवादिभिः आचरिते गोलिकाप्रहार प्रकरणे अस्माकं सुरक्षाबलेन एकः आतंकवादी मारितः, परम् अन्यः यः आसीत् पलायने सफलतां प्राप्तवान्। जम्मू कश्मीरे आतंकवादिभिः गत 4 दिवसेषु 5 नागरिकाः हताः। सप्तमदिनाङ्के श्रीनगरस्थे संगम ईदगाहे मानवतायाः शत्रुभिः विद्यालयस्य शिक्षकौ मारितौ। शुक्रवासरे एतयोः अन्तिमसंस्कारः विहितः। जनेषु आतंकवादं विरुध्य आक्रोशः अस्ति। राष्ट्रव्यापी सूच्यौषधाभियानान्तर्गतं देशे साम्प्रतं यावत् 93,90,00,000तः अपि अधिकानि कोरोना प्रतिरोधि सूच्यौषधानि वितरितानि। अधुना यावत् 67,63,00,000तः अधिकेभ्यः जनेभ्यः सूच्यौषधस्य प्रथमा मात्रा दत्ता। तत्रैव 26,27,00,000 जनाः द्वितीयमात्रां प्राप्तवन्तः। गुजरात प्रशासनेन एकमासस्य कृते गतिरोधवर्धनाय घोषणा कृता। प्रशासनेन कोरोना महामारीं निध्याय सावधानतायै निर्णयः एषः स्वीकृतः। अहमदाबाद, वडोदरा, सूरत, राजकोट, गांधीनगर, जूनागढ़, जामनगर, भावनगर प्रभृति नगरेषु रात्रिजनावरोधः एकमासस्य कृते वर्धितः। अस्य जनावरोधस्य आचरणं रात्रौ 12 वादनात् प्रातः 6 वादनं यावत् भविष्यति। हिमाचलप्रदेशे उपनिर्वाचनानि अभिलक्ष्य प्रचाराभियानं शनैः द्रुततरं भवति। नामांकनस्य अन्तिमे दिने अर्की विधानसभा क्षेत्रतः भाजपादलीयः प्रत्याशी रत्नपालसिंहः नामांकनपत्रं पूरितवान्। अत्र अवसरे केन्द्रीयः सूचना प्रसारण खेलमन्त्री अनुराग ठाकुरः अपि उपस्थितः आसीत्। श्री ठाकुरः अर्क्यां रत्नपालसिंहस्य पक्षे मतदानाय जनान् अनुरुद्धवान्। एक लोकसभा और 3 विधानसभा में जो चुनाव हो रहे हैं उन सभी में विजय हासिल करेगी। भारतीय जनता पार्टी ने कर्मठ कार्यकर्ताओं को टिकट दी है और आज अर्की में हमारे लोकप्रिय उम्मीदवार भाई रतनपाल सिंह जी के चुनाव अभियान में मैं आया हूँ। नामांकन इन्होंने आज दाखिल किया है। मैं अपनी ओर से और भारतीय जनता पार्टी की ओर से इनको बहुत सारी शुभकामनाएं देता हूँ।
अफगानिस्तानस्य कुन्दुज प्रान्ते शुक्रवासरे जाते भीषणे विस्फोटे शताधिकाः जनाः मृत्युम् उपगताः, अनेके अन्ये च व्रणिताः जाताः। स्थानीयस्य प्रशासनस्य अनुसारि एषा घटना शिया मस्जिदस्य समीपे अभवत्। सम्प्रति व्रणिताः चिकित्सालयेषु उपचारार्थं प्रवेशिताः सन्ति। एकविंशत्यधिक-द्विसहस्रतमवर्षस्य नोबेल् शान्तिपुरस्कारार्थं मारिया रेस्सा, दिमित्री मुराटोवः च चितौ स्तः। नॉर्वे स्थिता नोबेल् समितिः शुक्रवासरे एतदर्थं घोषणाम् अकरोत्। समित्या उक्तं यत् अभिव्यक्तेः स्वतन्त्रतायाः सुरक्षायै उभौ अपि प्रवर्तमानवर्षस्य शान्तिपुरस्कारेण सम्मानयिष्यते। 136 देशानां समूहैः समवायानाम् उपरि न्यूनतमव्यावसायिककरम् अधिकृत्य सहमतिः अभवत्। एकस्मात् कार्यक्रमात् अनन्तरं नीतौ परिवर्तनस्य प्रतीकः भविष्यति। 2023तमाब्दात् न्यूनातिन्यूनं 15% व्यावसायिककरं मानं स्थापयितुम् ऐतिहासिक्यां वैश्विकसन्धौ हस्ताक्षरम् अपि अभवत्। पञ्चवारं IPL विजेतृदलं मुम्बै इण्डियन्स् प्ले आफ् प्रक्रियातः बहिर्भूतम्। एतेन हैदराबादं 42 धावनाङ्कैः पराजितम्। अपरतः रॉयल चैलेंजर्स बेंगलुरु दलेन दिल्ली कैपिटल्स दलं 7 क्रीडकैः पराजितम्। श्वः दिल्ली चेन्नयोः मध्ये प्रथमं क्वालिफायर द्वन्द्वं भविष्यति। अद्य शारदीय नवरात्रस्य तृतीयः दिवसः अस्ति। शारदीय नवरात्रे दुर्गादेव्याः नवानां स्वरूपाणाम् अर्चना भवति। अद्य तृतीये दिवसे मातुः तृतीयस्वरूपस्य चन्द्रघण्टायाः, चतुर्थस्य स्वरूपस्य कूष्माण्डायाः च अर्चना भविष्यति। देशे कोविड दिङ्निर्देशानुसारि एव मन्दिरेषु जनाः अर्चनां कुर्वन्तः सन्ति। प्रिय दर्शकाः, भवतां समेषां प्रिय साप्ताहिक संस्कृतपत्रिकायाः वार्तावल्याः अभिनवस्य अङ्कस्य प्रसारणं शनिवासरे अर्थात् अद्य सायं 6 वादने DD न्यूज़ वाहिन्या भविष्यति। अस्य एव कार्यक्रमस्य पुनः प्रसारणं श्वः रविवासरे प्रातः 6:30 वादने भविष्यति। तावत् अवलोकयन्तु। कल्याणमाचरी It is the technical language of Navya Nyaya and the way the Shabdabodha is expressed, which is more relevant for computers and not the Sanskrit language. एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। भूयात् तावत् मङ्गलम्।